महावीराय नमः मंत्रिणे नमः मंगलस्वराय नमः प्रमदाय नमः प्रथमाय नमः राज्याय नमः विघ्नकर्त्रे नमः विघ्नहर्त्रे नमः विश्वनेत्रे नमः विराट्पतये नमः श्रीपतये नमः वाक्पतये नमः शृंगारिणे नमः आष्टवत्सलाय नमः शिवप्रियाय नमः शीघ्रकारिणे नमः शाश्वताय नमः बलाय नमः बलोचिताय नमः स्वात्मजाय नमः पुराणपुरुषाय नमः भूष्णे नमः पुष्करोत्तप्तिवारिणे नमः अग्रगण्याय नमः अग्रपूज्याय नमः अग्रगामिने नमः मातृकृते नमः दानेकरप्रभाय नमः सर्वस्मै नमः सर्वोपास्याय नमः सर्वकर्त्रे नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदाय नमः सर्वसिद्धे नमः पंचहस्ताय नमः पार्वतीनन्दनाय नमः प्रभवे नमः कुमारगुरवे नमः अक्षोभ्याय नमः कुञ्जरासुरभञ्जनाय नमः प्रमोदाय नमः मोदकप्रियाय नमः कान्तिमदे नमः ध्रुमदे नमः टीकाणिने नमः कवित्तफलप्रियाय नमः ब्रह्मचारिणे नमः ब्रह्मरूपिणे नमः नमो विद्यादानभुवे नमः विष्णवे नमः विष्णुप्रियाय नमः भक्तजीविताय नमः चितमन्मधाय नमः ऐश्वर्यकारणाय नमः ज्ञायसे नमः यक्षकिन्नरसेविताय नमः गंगासुताय नमः गणाधीशाय नमः गंभीरनिदाय नमः वटवे नमः अभीष्टवरदाय नमः ज्योतिषे नमः भक्तनिधे नमः भावगम्याय नमः मंगलप्रदाय नमः अव्यक्ताय नमः अपाकृत पराक्रमाय नमः सत्यधर्मिणे नमः सख्ये नमः सदामुनिधे नमः महेशाय नमः दिव्यांगाय नमः मणिकिंगिणी मेखलाय नमः समस्त देवतामूर्तये नमः सहिष्णवे नमः स्तोत्थिताय नमः विघातकारिणे नमः विश्वकृषे नमः विश्वरक्षाकृते नमः कल्याणगुरवे नमः उन्मत्तवेशाय नमः अपारपराक्रमाय नमः समस्त जगदाधाराय नमः सर्वैश्वर्यप्रदाय नमः आक्रान्तचितचित्प्रभवे नमः श्रीविघ्नेश्वराय नमः वरसिद्धिविनायकाय नमः नानाविध परिमलपत्रपुष्पसमूहं समर्पयामि। त्रिदलं त्रिगुणाकारं नेत्रं च त्रियायुधं जन्मपापसंहारं एकबिल्वं शिवार्पणम् दशाङ्गङ्गुकुलोपेतं सुगंधं तु मनोहरं गृहाण सर्वदेवेश उमापुत्र नमोस्तुते वसतिविनायकाय नमः धूपमाघ्रापयामि सर्वज्ञ सर्वलोकेश त्रैलोक्यतिविरापः गृहाण मङ्गलं दीपं रुद्रप्रिय नमोस्तुते वसतिविनायकाय नमः दीपान् दर्शयामि धूपदीपान्तं शुद्ध आचमनं समर्पयामि। फलं नारिकेलफलं दिव्यं गृह्यतां जगतःपदे मया दत्तां कृष्णनैवेद्यं विघ्ननायका ईप्तं मे वरं देहि वसतिविनायकाय नमः नारिकेलफलंभावनिष्ठोभावनैवेद्यं समर्पयामि। प्राणाय नमः पानाय नमः व्यानाय नमः उदानाय नमः समानाय नमः मध्ये मध्ये पानीयं समर्पयामि उत्तरापोषं समर्पयामि हस्तप्रक्षालं समर्पयामि। पानीयं देहितं मया भक्ता शिवापुत्रगृहाणगणनायका वसतिविनायकाय नमः उत्तरापोषं समर्पयामि। मलयाचल संभूतं पुष्करेण सुमिश्रितं रोज्जत्तनं तीर्थं विद्यतां गणनायका हस्तप्रक्षालं समर्पयामि। भूगीपरसमायुक्तं नागबलिताचं समायुक्तं ताम्बूलं परिकृष्यतां ताम्बूलं समर्पयामि। हिरण्यगर्भगर्भस्त्वं हेमबीजं हिरण्यगर्भगर्भस्त्वं हेमबीजं विभावतो अनन्त्यपुण्यप्रदो शान्तिप्रयच्छ मे। वल्लभदक्षिणां समर्पयामि। గన్నేరు తామరలు తంగేడు తరచుగాను పుష్పజాతులు తెచ్చి పూజించు నేనిప్పుడు బహుబుద్ధి గణపతికి బాగుగాను। జయమంగళం నిత్య శుభమంగళం జయమంగళం నిత్య శుభమంగళం ఓ బొజ్జ గణపయ్య నీవంటూ నేనయ్య ఉండ్రాళ్ళ మీదకి దండు పంపు
కమ్మని నెయ్యును కడుముద్ద పప్పును బొజ్జ విరగా తినచు పొరలుచూను జయమంగళం నిత్య శుభమంగళం జయమంగళం నిత్య శుభమంగళం మారేడు నేరేడు మాది ఫలంబులు ఖర్జూర పనసలు కదలికములు చాలా నిత్యదను చనువుతోను జయమంగళం నిత్య శుభమంగళం జయమంగళం నిత్య శుభమంగళం जय बोलो गणेश महाराज की जय बोलो वो गणपति की जय बोलो अम्बा भवानी माता की मंगलं गणनाथाय मंगलं हरसूनवे मंगलं विघ्नराजाय विघ्नहर्त्रेस्तु मंगलं परसिद्धि विनायकाय नमः कर्पूर मंगल नीराजन दीपं समर्पयामि यान्त्रं शुद्ध आचमनं समर्पयामि बोल विघ्नेश्वर भगवान की